अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नम ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिसिद्धान्त सरस्वतीति नामिने। कैलासशिखरे रम्ये गौरी पप्रच्छ शङ्करं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकैः ब्रह्मविष्णुसुरादिभिः। सत्यं पठति देवेश कस्य स्तोत्रं महेश्वर। आश्चर्यमिदमत्यन्तं जायते मम शङ्कर। तत्प्राणेश महाप्राज्ञ संशयं छिन्दि मे प्रभो। श्रीमहादेव उवाच। धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने। स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि। गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानि स्वात् तस्माद् यत्नेन गोपयेत्। इति रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्य तुरङ्गमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं। तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवः चित्स्वरूपी जनार्दनः संसारसागरोत्तार कारणाय स्मृणां सदा। श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकामदः बृन्दावनविहाराय गोपालं रूपमुद्वहान्। मुरलीवादनाधारी राधायै प्रीतिमावहन् अंसांसेभ्यः समुन्मील्य पूर्णरूपकलायुतः। श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोदितः धरणीरूपिणी माता यशोदानन्दगेहिनी। द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः। ब्रह्मण्याभ्यर्थितो देवो देवैरपि सुरेश्वरिः। जातो वन्यां च मुदितो मुरलीवादनेच्छया। स्त्रिया सार्धं वचः कृत्वा ततो जातो महीतले। संसारसारसर्वस्वं श्यामलं महदुज्ज्वलं एतज्ज्योतिरहं वन्द्यं चिन्तयामि सनातनं। गौरतेजो विनायस्तु श्यामतेजो समर्चयेत्। जपेद्वाध्यायते वापि स भवेत् पातकी शिवे। स ब्रह्मः सुरापी च स्वर्णस्तेयी च पञ्चमः। एतैर्दोषैर्विलिप्येत तेजोभेदान्महेश्वरी। तस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकं। तस्मादिदं महादेवी गोपालेनैव भाषितं। दुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले। ततः पृष्टवती राधा सन्देहं भेदमात्मनः। निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी। श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च। ततो नारद तत्सर्वे विरला वैष्णवस्तथा। कलौ जानन्ति देवेशी गोपनीयं प्रयत्नतः। शठाय कृपणायाथ डाम्बिकाय सुरेश्वरी। ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत्। ॐ अस्य श्रीगोपालसहस्रनामस्तोत्रमहामन्त्रस्य श्रीनारदऋषिः, अनुष्टुप् छन्दः, श्रीगोपालो देवता, कामो बीजं, मायाशक्तिः, चन्द्रः कीलकं, श्रीकृष्णचन्द्रभक्तिफलप्राप्तये श्रीगोपालसहस्रनामस्तोत्रजपे विनियोगः। ध्यानं तुल्येन्दीवरकान्तमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। कस्तूरीतिलकं ललाटपलके वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयति गोपालचूडामणि। श्रीगोपालसहस्रनामस्तोत्रम्। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः। ॐ श्रीगोपालो महीपालो वेदवेदाङ्गपारगः कृष्णः कमलपत्राक्षः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्धर्ता जगद्वसुः मत्स्यो भीमः कुहूभर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेशो महाचन्द्रः सर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकः सुभावहः दुर्वासाः कपिलो भौमः सिन्धुः सागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रः गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामवरप्रदः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारकृपाकारः कोकिलस्वरभूषणः रामो नीलाम्बरोद्वेवो हलिद्विविधमर्धनः सहस्राक्षपुरी भेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारतिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो धरापतिरुधारधीः श्रीपतिः श्रीमान् मापतिः प्रतिराजः बृन्दापतिः कुलं ग्रामी धाम ब्रह्म सनातनः रेवतीरमणो रामः प्रियश्चञ्चललोचनः रामायणशरीरश्च रामो रामः श्रियपतिः सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः राधा राधयिता राधी राधा चित्तप्रमोदकः राधारतिसुखोपेतो राधामोहनतत्परः राधावशीकरो राधा हृदयाम्बोजषट्पदः राधालिङ्गनसम्मोदो राधानर्तनकौतुकः राधा सञ्जातसम्प्रीति राधा कामफलप्रदः बृन्दापतिः कोकनिधिः कोकशोकविनाशनः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दासरथी रामो भृगुवंशसमुद्भवः आत्मा रामोचितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुभवो भावी काश्यपिः करुणानिधिः कोलाहलो हलो हाली हली हलधरप्रियः राधामुखाब्जमार्ताण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वरुणीप्रया रोहिणी हृदयानन्दी वसुदेवात्मजो बलिः नीलाम्बरधरो रोहिणेयो जरासन्धवदो मलः नागो जवाम्बो विदुरो वीरः वरदो बली। गोपदो विजयी विद्वान् शिपिविष्ठः सनातनः परशुरामवचोग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिनिघातकः द्वारकावास तद्वज्ञो हृतासुनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरप्रभुः विभुः सरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशकः वामनो वामनीभूतो वामनो वामनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानो दामबद्धाह्वयीशमी भक्तानुकारी भगवान् केशवोचलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविघाती च पूतना मोक्षदायकः कुब्जा विनोदिनी भगवान् कंसमृत्युर्महामुखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यः चन्द्रकोटिसुशीतलः रविकोटिप्रतीकासो वायकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तश्च महामायी मदोत्कटः ताटकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिदबन्धनः खरदूषणसंहारी साकेतपुरवासवान् चन्द्रावडिपतिः कूलः केशिकंसवधूमरः माधवो मधुहा माध्वी माध्विको माधवी विभुः मुञ्जाटवीगाहमानो धेनुकारिर्दशात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा ताळवनोद्देशी भाण्डीरवनशङ्करः तृणावर्तकृपाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा वदनाब्जमधूत्कटः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्ग रङ्गी रङ्गमहीरुहः कामः कामारिभक्तश्च पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः सर्वतो ग्रामो नदी वनपल्लवः पद्मनाभः सुरज्येष्ठो ब्रह्मरुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिणो ग्रही गणाश्रयो गणाध्यक्षो क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरावल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामनाः यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खसूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुणः फल्गुणसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामप्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसुरो भावो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशशिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमालाविभूषणः तुलसीदामसौभाग्यो जालन्धरविनाशनः सूरः सूर्यो मृकण्डुश्च भास्वरो विश्वपूजितः रविस्तमोहा वह्निश्च बाडवो बडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो बृन्दानाथो वरोधक प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयूरजः राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः सुधामयो मृतमयो योगिनां वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुश्चीपतिः। वंशी वंशधरो लोको विलोको मोहनासनः। रवरावो रवो रावो वलो वालो हलाहकः। शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः। पारदः पावनो हंसो हंसारूढो जगत्पतिः। मोहिनी मोहनो मायी महामायो महासुखी। वृषो वृषाकपिः कालः काली दमनकारकः। कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः। कोमलो वारुणी राजा जलजो जलधारकः। हारकः सर्वपापघ्नः परमेष्ठी पितामहः। खड्गधारी कृपाकारी राधारमणसुन्दरः। द्वादशारण्यसम्भोगी शेषनागफणालयः। कामश्यामसुखश्रीदः श्रीपतिः श्रीनिधिकृतिः। हरिर्हरो नरो नारो नरोत्तमयिषु प्रियः। गोपालचित्तहर्ता च कर्ता संसारतारकः। आदिदेवो महादेवो गौरी गुरुरनाश्रयः। साधुर्मधुर्विधुर्धाता त्राता क्रूरपरायणः। रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः। वनं वनी वनाध्यक्षो महो वन्द्यो महामुनिः। स्यमन्तकमणि प्राज्ञः विघ्नो विघ्नविनाशकः। गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः। वार्धन्यो वर्धनो वर्धी वर्धिष्णुस्त्वसुखप्रियः। वर्धतो वर्धको वृद्धो बृन्दारकजनप्रियः। गोपालरमणी भर्ता साम्बकुष्ठविनाशनः। रुक्मिणी हरणप्रेमा प्रेमी चन्द्रावलीपतिः। श्रीकर्ता विश्वभर्ता च नारायणनरो बली। गणो गणपतिश्चैव दत्तात्रेयो महामुनिः। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः। स्वश्रेयसं शिवं भद्रं भावुकं भवुकं शुभं। शुभात्मकशुभः प्रशस्तो मेघनादः। ब्रह्मण्यदेवो दीवानामुद्धारकरणक्षमः। कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः। कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः। नन्दो नन्दी महानन्दी मादी मादनकः किली। मिली हिली गिली गोली गोलो गोलालयो गुली। गुग्गिली मारकी साखी वटः पिप्पलकः कृती। म्लेच्छः कालहर्ता च यशोदा यश एव च। अच्युतः केशवो विष्णु हरिसत्यो जनार्दनः। हंसो नारायणो नीलो लीनो भक्तिपरायणः। जानकी वल्लभो रामो विरामो विशनासनः। सिंहभानुर्महाभानुर्वीरभानुर्महोदधिः। समुद्रोऽब्धिरकूपारः पारावारः सरित्पतिः। गोकुलानन्दकारी च प्रतिज्ञापरिपालकः। सदा रामः कृपारामो महारामो धनुर्धरः। पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः। कमलास्वतरो रामो रामायणप्रवर्तकः। दौर्दिवो दिवसो दिव्यो भव्यो भागी भयावहः। पार्वती भाग्यसहितो भर्ता लक्ष्मी सहायवान्। विलासी साहसी सर्वी गर्वी गर्वितलोचनः। सुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः। यमो यमारिर्यमनो यमी यमविघातकः। पंसुली पांसुली पांसुः पाण्डुरर्जुनवल्लभः। ललिता चन्द्रिका माला माली मालाम्बुजाश्रयः। अम्बुजाक्षो महायक्षो दक्षिश्चिन्तामणिप्रभुः। मणिर्दिनमणिश्चैव केदारो बदरीश्रयः। बदरीवनसम्प्रीतो व्यासः सत्यवती सुतः। अमरारिनिहन्ता च सुधा सिन्धुविधूदयः। चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः। श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः। श्रीपतिः पुण्डरीकाक्ष पद्मनाभो जगत्पतिः। वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः। नारायणः परं धाम देवो देव महेश्वरः। चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः। भगवान् सर्वभूतेषु गोपालः सर्वपालकः। अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः। निराधारो निराकारो निराभासो निराश्रयः। पुरुषप्रणवातीतो मुकुन्दः परमेश्वरः। क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मधुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवसङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासा वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीतासनो विभुः पुराणः पुरुषश्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्रधराः सारङ्गपाणिश्चतुर्भुजः गदाधरसुरार्तिघ्नो गोविन्दो नन्दकायुधः बृन्दावनचरः सौरिर्वेणुवाद्यविशारदः तृणावर्तास्तको भीम साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनानृकेसरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुप्राज्ञो प्रत्यर्क्यस्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवसंस्तुतः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततनुर्गोपा गोपिकापरिवेष्टितः पुल्लारविन्दनयनश्चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो बर्हिबर्हावतंसकः मुरळीनिनादाह्लादो दिव्यमाल्याम्बरावृतः सुकपोलयुगः शुभ्रूयुगलः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् सुबलक्षणः फेनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणो वेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगुलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधान्मन्मथवैभवः गोपनारी प्रियादान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिश्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरः सुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्य भीकरो यदुशेखरः जरासन्धकुलध्वंसी कंसारातिः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्ष्मणासमुपासितः सुधाकरकुलोच्चातो अनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकापट्टणस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीसो भोगमोक्षैकदायकः वेदान्तवेद्यसंवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यो दायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीर सर्वभावज्ञ सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरतः सत्यधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तवस्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुव्यखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः। कौन्तेय प्रियबन्धुश्च पार्थस्यन्दनसारथिः। नारसिंहो महावीरस्तम्भजातो महाबलः। प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः। उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः। गजेन्द्रवरस्वामी सर्वदेवनमस्कृतः। शेषपर्यङ्कशयनो वैनतेयरथोजयी। अव्याहतबलैश्वर्या सम्पन्नः पूर्णमानसः। योगेश्वरेश्वरक्षेत्रज्ञो साक्षी ज्ञानदायकः। योगिहृत्पङ्कजवासो योगमायी समन्वितः। नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः। सुषुम्नामार्गसञ्चारी देवास्यन्तरसंस्थितः। देहेन्द्रियमनःप्राण साक्षी चेतः प्रसादकः। सूक्ष्मसर्वगतो देहज्ञानदर्पणगोचरः। तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः। ब्राह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्रमः। श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। समस्तभुवनाधारः समस्तप्राणरक्षकः। समस्तः सर्वभावज्ञो गोपिका प्राणवल्लभः। नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलम्। व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः। पूर्णानन्दघनीभूतो गोपवेषधरो हरिः। कलापकुसुमश्यामः कोमलः शान्तविग्रहः। गोपाङ्गनावृतोऽनन्तो बृन्दावनसमाश्रयः। वेणुनादरतश्रेष्ठो देवानां हितकारकः। जलक्रीडासमासक्तो नवनीतस्य तस्करः। गोपालकामिनीजारश्चोरजारशिखामणिः। परञ्ज्योतिः पराकाशः परावासपरिस्फुटः। अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः। समस्तकोटिमहामन्त्रशेखरो देवशेखरः। विज्ञानज्ञानसन्दानस्तेजोराशिर्जगत्पतिः। भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः। भक्तदारिद्र्यसमनो भक्तानां प्रीतिदायकः। भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः। भक्ताभीष्टप्रदः सर्व भक्ताघौघनिकृन्तकः। अपारकरुणा सिन्धुर्भगवान् भक्ततत्परः। अथ माहात्म्यम्। इति श्रीराधिकानाथा नाम्नां सहस्रमीरितं। स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं। वैष्णवानां प्रियकरं महादारिद्र्यनाशनं। ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा। परद्रव्यापहरणं परद्वेषसमन्वितं। मानसं वाचकं कायं यत्पापं पापसम्भवं। सहस्रनामपठनात् सर्वे नश्यन्ति तत्क्षणात्। महादारिद्र्ययुक्तो वै वैष्णवो विष्णुभक्तिमान्। कार्तिक्यां यः पठेद्रात्रौ शतमष्टोत्तरं क्रमात्। पीताम्बरधरो धीमान् सुगन्धि पुष्पचन्दनैः। पुस्तकं पूजयित्वा च नैवेद्यादिभिरेव च। राधाध्यानाङ्कितो धीरो वनमालाविभूषितः। शतमष्टोत्तरं देवी पठेन्नाम सहस्रकं। चैत्रे कृष्णे च शुक्ले च कुहू संक्रान्तिवासरे। पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेत् क्षणात्। तुलसीमालया युक्तो वैष्णवो भक्तितत्परः। रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे। ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः। पठेन्नाम सहस्रं च ततः सिद्धिः प्रजायते। महानिशायां सततं वैष्णवो यः पठेत् सदा। देशान्तरगता लक्ष्मीः समायाति न संशयः। त्रैलोक्ये तु महादेवी सुन्दर्यः काममोहिताः। मुग्धा स्वयं मया यान्ति वैष्णवं च भजन्ति ताः। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। गर्भिणी जनयेत् पुत्रं कन्या विन्दति सत्पतिं। राजानो वश्यतां यान्ति किं पुनः क्षुद्रमानुषाः। सहस्रनामश्रवणात् पठनात् पूजवात् प्रिये। धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः। वंशीवटे चान्यवटे तथा पिप्पलकेऽथवा। कदम्बपातपतले श्रीगोपालस्य निधौ। यः पठेद्वैष्णवो नित्यं स याति हरिमन्दिरम्। कृष्णेनोक्तं राधिकायै मया प्रोक्तं पुरा शिवे। नारदाय मया प्रोक्तं नारदेन प्रकाशितं। मया तव वरारोहे प्रोक्तमेतत् सुदुर्लभं। गोपनीयं प्रयत्नेन न प्रकाश्यं कदाचन। शठाय पापिने चैव लम्पटाय विशेषतः। न दातव्यं न दातव्यं न दातव्यं कदाचन। देयं शान्ताय शिष्याय विष्णुभक्तिरताय च। गोदानब्रह्मयज्ञादिर्वाजपेयसतस्य च। अश्वमेधसहस्रस्य फलं पादे भवेत् ध्रुवम्। मोहनं स्तम्भनं चैव मारणोच्चाटनादिकं। यद्यद्वाञ्छति चित्तेन तत्तत्प्राप्नोति वैष्णवः। एकादश्यां नरस्नात्वा सुगन्धद्रव्यतैलकैः। आहारं ब्राह्मणे दत्त्वा दक्षिणां सर्वभूषणं। ततः प्रारम्भकर्तासौ सर्वं प्राप्नोति मानवः। शतावृत्तसहस्रं च यः पठेद्वैष्णवो जनः। श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात्। यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति। न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित्। सर्पादिभूतयक्षाद्या नश्यन्ते नात्र संशयः। श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा। यद्गृहे च सहस्रं च नाम्नां तिष्ठति पूजितम्। ॐ तत्सत्। इति श्रीसम्मोहनतन्त्रे हरगौरी संवादे श्रीगोपालसहस्रनामस्तोत्रं सम्पूर्णं। हरिः ॐ।